गङ्गालहरी स्तोत्रम् समृद्धं सौभाग्यं सकलवसुधायाः किमपि तन् महेश्वर्यं लीलाजनितजगतः खण्डपरशोः श्रुतीनां सर्वस्वं सुकृतमतमूर्तं सुमनसां सुधासोदर्यं ते सलिलमशिवं नः शमयतु दरिद्राणां दैत्यं दुरितमतदुर्वासनहृदां द्रुतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिम् अपि द्रागा विद्या द्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः उदच्छन्मर्माताण्ड स्फुटकपटहेरम्बजननी कटाक्षव्याक्षेपचनजनित संक्षोभनिवाहाः भवन्तु त्वङ्गान्तो हरिशिरसि गङ्गातानुभुव स्तरङ्गाः प्रोत्तुङ्गा दुरितभयभङ्गाय भवताम् तवालम्बादम्बस्फुरदल दुर्गवेन सहसा मया सर्वेव ज्ञासरनिमत नीताः सुरगणाः इदानीमौदस्यां भजसि यदि भागीरथि तथा निराधारो हा रोदिमि कथय केशामिह पुरः स्मृतिं याता पुंसामकृत सुकृतानमिपि च या हरत्यन्तस्तन्द्रां तिमिरमिव चन्द्रां शुसरणिः इयं सा ते मूर्तिः सकलसुरसंसेव्य सलिला ममान्तः सन्तापं त्रिविधमपि पापं च हरताम् अपि प्राज्यं राज्यं तृणमिव परित्यज्य सहसा विलोलध्वानीरं तव जननि तीरं शितवतां सुदातः स्वादीयस्स ललिलभरमातृप्ति पिबतां जानानामानन्दः परिहसति निवार्णपदवीं प्रभाते स्नातीनां नृपतिरमणीनां कुचतटी गतो यावन्मातर्मिलति तव तोयैर्मृगमदः मृगास्तावद्धैमानि कशतसहस्रै परिवृता विशन्ति स्वच्छन्दं विमलवपुषो नन्दनवनं स्मृतं सद्यः स्वान्तं विरचयति शान्तं सकृदपि प्रगीतं यत्पापं झटिति भवतापं च हरति इदं तदङ्गेति श्रवणरमणीयं खलु पदं मम प्राणप्रान्ते वदनकमलान्तर्विलसतु यदन्तः केलन्तो बहुलतर सन्तोषभरिता न काकानाकाधीरश्वर नगरसाकाङ्क्ष मनसः निवासालोकानां जनिमरणशोकापहरणं तदेतत्ते तीरं श्रमशमनधीरं भवतु नः न यत् साक्षाद्वैदैरपि गलितभेदैरवसितं न यस्मिन् जीवानां प्रसरति मनोवागवसरः निराकारं नित्यं निजमहिमनिर्वासिततमो विशुद्धं यत्तत्त्वं सुरतटिनि तत्त्वं न विषयः महादानैर्यानैर्बहुविधविधानैरपि चयन न लभ्यं दोराभिः सुविमलतपोराशिभिरपि अचिन्त्यं तद्विष्णोः पदम् अखिलासादराणतया ददाना केनासि त्वमिह तुलनीया कथय नः नृणामीक्षामात्रादपि परिहरत्या भवमयं शिवायास्ते मूर्तेः क इह महिमानं निगदतु अमर्षं लानायाः परममनुरोधं गिरिभुवो विहाय श्रीकण्ठः शिरसि नियतं धारयति यां विनिन्दान्युन्मत्तैरपि च परिहार्याणि पतितैर्रवाक्ष्यानि वाक्यैः सपुलकमपस्यानि पिशुनैः हरन्ति लोकानामनवरतमेनांसि कियतां कदाप्यश्रान्तां त्वं जगति पुनरेका विजयसे स्खलन्ति सर्वलोकादवनितलशोकापह्यतये जटाजूटग्रन्थौ यदसि विनिबद्धा पुरभिदा अयेन् निर्लोभानामपि मनसि लोभं जनयतां गुणानामेवायं तव जननि दोषः परिणतः जडानन्दान् षड्गुण प्रकृति बधिरानुक्ति विकलान् ग्रहग्रस्तानस्ता किल दुरित निस्तारसरणीन् निलिम्पैर्निर्मुक्त्यानपि च निरयान्त निर्पततो नरानम्बं त्रातुं त्वमिह परमं भेषजमसि स्वभावा स्वच्छानां सहज शिशिरानमयामपारस्ते मातर्जयति महिमा कोऽपि जगति मुदायं गायन्ति द्युतलमनवद्य द्युतिभृतः समासाद्याद्यापि स्फुटपुलक सान्द्राः सगरजाः
कृतचुद्रेण कस्तानतजटिति सन्तप्तमनसः समुद्वन्तुं सन्ति त्रिभुवनतले तीर्थनिवाहाः अपि प्रायश्चित्तप्रसरणपथातीतचरिता नरान्नूरीकर्तुं त्वमिव जननि त्वं विजयसे निदानं धर्माणां किमपि च विधानं नवमुदां प्रदानं तीर्थानाममलिपरिधानं त्रिजगतः समाधानं बुद्धेरथ खलु तिरो दानमधियां श्रियामादानं नः परिहरतु तापं तव वपुः पुरोधावं दावं द्रविणमधिरागूर्णि तदृशां महीपानां नानातरुणतरक्केदस्य नियतं ममैवायं मन्तुः स्वहितशतहन्तुर्जडधियो वियोगस्ते मातर्यदिह करुणातः क्षणमपि मरुल्लीलालोलहरि लुलिताम्बोजपटली स्खलत्पां स्रुवातच्चूर्ण विसरत्कौङ्कुमरुचि सुरस्त्रीवक्षोज जरदग गुरुजाम्बलजटिलं जलं ते जम्बालं मम जननजालं जरयतु समुत्पत्तिः पद्मारमण पदपद्मालनखा निवासः कन्दर्पप्रतिभटजटा जूटभवने अतायं व्यासङ्गो हतपति तनिस्तारणविधौ न कस्मादुष्कर्षस्त्वव जननि जागर्तु जगति नगेभ्यो यान्तीनां कथय तटिनीनां कथमया पुराणां संहर्तु सुरधुनि कपर्दोदि रुरुहे कथा वा श्रीभर्तुः पदकमलमक्षालि सलिलैर्स्तुलालेशो यस्यां तव जननि दीयेत कविभिः विदत्तां निशङ्कं निरवधि समाधिं विधिरहो सुखं शेषे शेतां हरिरविरतं नृत्यतु हरः कृतं प्रायश्चित्तैरलमत तपोदानयजनैः सवित्री कामानां यदि जगति जागर्ति जननी अनाथः स्नेहाद्दां विगलितगतिः पुण्यगतितां पतन् विश्वाद्वद्री गदविगलितः सिद्धपिशजं सुधा सिन्धुं तृष्णाकुलित हृदयो मातरमयं शिशु सम्प्राप्त स्वात्ममिह विदत्याः समुचितं विलीनो वैवस्वत नगर कोलाहलभरो गता दूता दूरं क्वचिदपि परेतान् मृगयितुं विमानानां व्रातो विदलयति वीर्तिर्दिविशदां कथा ते कल्याणी यतवदि मही मण्डलमागात् स्फुरत्कामक्रोधप्रबलतर सञ्जातजटिल ज्वरज्वालाजालज्वलितवपुषां नः प्रतिदिनं हरन्तां सन्तापं कमपि मरुदुल्लासलहरि छटाचञ्चत्पातः कनसरणयो दिव्यसरितः इदं हि ब्रह्माण्डं सकलभुवनाभोगभवनं तरङ्गैर्यस्यान्तर्लुटन्ति परितस्ति सिन्धुकमिव स एष श्रीकण्ठप्रविततटा जटाजूटजटिलो जलानां सङ्गातस्तव जननि तापं हरतु नः त्रपन्ते तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करं कर्णे कुर्वन्यत्यपि किल कपालिप्रभृतयः इमं त्वं मामम्बं त्वमियमनुकम्पर्दा हृदये पुनाना सर्वेषां मगनमथनदर्पं दलयसि श्वपाकानां व्रातैरमिता विचिकित्साविचलितैर्विमुक्तानामेकं किल सदनमेनः परिषदाम् अहो मामृदर्तुं जननि घटयन्त्याः परिकरं तव श्लाघां कर्तुं कथमिव समर्थो नरपशुः न कोऽप्येतावन्तं खलु समयमारभ्य मिलितो यदुद्वाराद्भवति जगतो विस्मयभरः इति मीहां ते मनसि चिरकालं स्थितवती मयं सम्प्राप्तोऽहं सकलयितुमम्ब प्रणयनः श्रववृत्तिस्याङ्गो नियतमत मिथ्याप्रलपनं कुतर्केष्वभ्यासः सततपरपै शून्यमननम् अपि श्रावं मम तु पुनरेवं गुणगणा नृते त्वत्को नाम क्षणमपि निरीक्षेतवदनं विशालाभ्यामाभ्यां किमिह नयनाभ्यां खलु फलं न याम्या मालीडा परमरमणीया तव तनुः अयं हि न्यक्तकरो जननि मनुजस्य श्रवणयोर्ययोर्नान्तर्यातस्व लहरिलीला कलकलः विमानैः स्वच्छन्दं सुरपुरमयन्ति
सुकृतिनः पतन्ति द्राक् पापाजननि नरकान्तः परवशाः विभागोऽयं तस्मिन् शुभमयमूर्तो जनपदे न यत्र त्वं लीलादलितमनुजा शेषकलुषा अपि घ्नन्तो विप्नानविरतमुषन्तो गुरुसतीः पिबन्तो मैरेयं पुनरपि हरन्तश्च कनकं विहाय त्वय्यन्ते तनुमतनुदानाद्वरजुषा मुपर्यम्ब क्रीडन् यत्किल सुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति सततं यः सुमनसां क्षणादेव प्राणानपि विरह शस्त्रक्षतः यदां त्वदीयानां लीलाचलितलहरीणां व्यतिकरात् पुनीते सोऽपि त्रागः पवमानस्त्रिभुवनं कियन्तः सत्येके नियतमिह लोकार्थघटकाः परे पूतात्मनः कति च परलोकप्रणयिनः सुखं शेते मातस्तव खलु कृपातः पुनरयं जगन्नाथः शाश्वत्त्वयि निहितलोकद्वयभरः भवत्या हि भ्रात्यादमपतितपाखण्डपरिषत् परित्राणस्नेहश्लतयितुमशक्यः खलु यथा ममाप्येवं प्रेमा दुरितनिवहेष्वम्ब जगति स्वभावोऽयं सर्वैरपि कलयतो दुष्परिहरः पदोषान्तर्नृत्यत् पुरमतनलीलोद्धृतजटा तटाभोगप्रेङ्कल्ल हरिभुज सन्तानविभूतिः विलक्रोडक्रीडज्वलडमरु डङ्कार सुभग स्थिरो दत्तां तापं त्रिदशतटिनी ताण्डवविधिः सदैव त्वय्येवार्पित कुशलचिन्ताभिरामिमं यदि त्वं मामम्ब त्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयं त्रिभुवनतलादस्तमयते निराधारा चेयं भवति खलु निर्व्याजकरुणा कपर्दादुल्लस्य प्रणयमिलदर्गाङ्गयुवतेः पुरारे प्रेक्षन्त्यो मृदुलतरसीमन्तसरणौ भवन्त्यासापन्त्य स्फुरितनयनं कोमलरुचा करेणाक्षिप्तास्ते जननि विजयन्तां लहरयः प्रपद्यन्ते लोकाः कति न भवतीमत्र भवति मुपादिस्तत्रायं स्फुरति यदभीष्टं वितरसि शपेतुभ्यं मातर्मम तु पुनरात्मा सुरधुनि स्वभावा देव त्वय्यमितमनुरगां विधृतवनां ललाटे याल्लोकैरिह खलु सलीलं तिलकिता तमोहन्तुं दत्ते तरुणतरमार्ताण्डतुलनां विलुम्पन्ति सद्यो विधिलिखितदुर्वर्णसरणिं त्वदीया सा मृत्स्ना मम हरतु कृत्स्नापि शुचं नरान्मूढांस्तज्जनपदसमासक्तमनसो हसन्तः सोल्लासं विकचुक सुमव्रातमिषतः पुनानाः सौरभ्यैः सततमलिनो नित्यमालिनान् सखायो नः सन्तु त्रिदशतटिनी तीरतरवः जयन्त्येके देवान् कठिनतर सेवांस्तदपरे वितानव्यासक्ता यमनियमरक्ताः कतिपये अहं तु त्वन्नामस्मरण कृतकामस्त्रीपतगे जगज्जालं जननि तृणजालेन सदृशम् अविश्रन्तं जन्मावधि सुकृतजन्मार्जनकृतां सतां श्रेयः कर्तुं कतिनः सन्ति विबुधाः निरस्तालम्बा नाम कृत सुकृतानां तु भवति विना मुष्मिं लोकेन परमवलोके हितकरं पयः पीत्वा मातस्तव सपति यातः सहचरैर्विमूढैः संरन्तुं क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सुङ्गो मृदुपवनसञ्चारशिशिरे चिरादुर्निद्रं मां सदैहृदये शायय चिरं बधानदाग्रेव दृढिमरमणीयं परिकरं किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः न कुर्यास्त्वं हेलामितरजनसाधारणतया जगन्नाथस्यायं सुरधुनि समुद्वारसमयः शरच्चन्द्रश्वेतां शशिशकलश्वेतालमुकुटां करैः कुम्भाम्बजो वरभयनिरसोच ददतीं सुधाधाराकाराभरणवसनां शुभ्रमकर स्थितां त्वां ये ध्यायन्त्युदधति न तेषां परिभवः धरस्मितसमुल्लसद्वदनकान्तिपूरामृते भवज्वलनभर्जिताननि
शूर्मूर्जयन्ती नरान् चिते कमय चन्द्रिकाचय य च मत्कृते तन्वितीं तनोतु मम शन्तनोः सपदि शन्तनोरङ्गना मन्तैर्मीलितमौषधैर्मुकुलितं त्रस्तं सुराणां गणैः स्रस्तं सान्द्रसुधारसैर्विदलितं गारुत्मतैग्रावभिः वीचिचालितकालिया हितपते स्वर्लोककल्लोलनि त्वं पापतिरायुधुना मम भवज्ज्वला वालीडात्मनः द्यूते नागेन्द्रकृत्ति प्रथमगानमनिश्रेणि नन्दीन्दुमुख्यं सर्वस्वं हरित्वा स्वमत पुरभिदिद्राक् पणे कर्तुकामे साकूतं हैमवत्या मृदुलहसितया वीक्षितायास्तवाम्ब व्यालोलालासिव अल्गहल् हरिनटघटी ताण्डवं नः पुनातु विभूषितानङ्गरिपूत्तमाङ्गा सद्यः कृतानेकजानाति भङ्गा मनोहरो तुङ्गचलत्तरङ्गा गङ्गा ममाङ्गान्यमलीकरेतु इमां पीयूषलहरीं जगन्नाथेन निर्मितां यः पठेत् तस्य सर्वत्र जायन्ते सुखसम्पदः।